श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि अङ्गेष्वानन्दमुख्यश्रुतिशिखरमिळद्दण्डकं गण्डपूर्वं प्रागेवाभ्यस्य षट्सु प्रतिदिशमनगम्यस्य शुद्धास्त्रबन्धाः पक्षिव्यत्यस्तपक्षद्वितयमुखपुटप्रस्फुटोदारतारं मन्त्रं गारुत्मतं तं हुतवः दयिता शेखरं शीलयामः अङ्गेष्वानन्दमुख्यश्रुतिशिखरमिळद्दण्डकं गण्डपूर्वं प्रागेवाभ्यस्य षट्सु प्रतिदिशमनघम्यस्य शुद्धास्त्रबन्धाः पक्षिव्यत्यस्तपक्षद्वितयमुखपुटप्रस्फुटोदारतारं मन्त्रं गारुत्मतं तं हुतवः दयिता शेखरं शीलयामः वेदस्वार्थाधिरूढो बहिरभिव्यक्तिमभ्येति यस्यां सिद्धिः साङ्कर्षणी सा परिणमति यया सापवर्गत्रिवर्गा प्राणस्य प्राणमन्यं प्रणिहितमनसो यत्र निर्धारयन्ति प्राची सा ब्रह्मविद्या परिचितगहना पातु गारुत्मतीनः नेत्रं गायत्रमूचे त्रिवृदिति च शिरो नामधेयं यजोंषि छन्दांस्यङ्गानिधिष्ण्यात्मभिरजनिषभैः विग्रहो वामदेव्यम् यस्य स्तोमात्मनोऽसौ बृहदितरगरुत्तादृशां पुच्छः स्वाच्छन्द्यं नः प्रसूतां श्रुतिशतशिखराभिष्टुदात्मा गरुत्मान् योऽयं धत्ते स्वनिष्ठं वहनमपि वरः स्पर्शितो येन यस्मै यस्माद्यस्याः वश्रीः विदधति भजनं यत्र यत्रेति सन्तः प्रायो देवस्य इत्थं हरिगरुडभिदा कल्पिता रोहवाह स्वाभाव्यः स्वात्मभव्यः प्रतिशतु शकुनि ब्रह्म सब्रह्मतां नः एको विष्णोद्वितीयस्त्रिचतुरविदितं पञ्चवर्णी रहस्यं षाड्गुण्यस्मेरसप्तस्वरगतिः अणिमाद्यष्टसम्पन्नवात्मा देवो दर्वीकरारिर्दशशतनयनारातिसाहस्रलक्षैः विक्रीडत्पक्षकोटिर्विघटयतु भयं वीतसङ्ख्योदयो नः सत्याद्यैः सात्वतादिप्रथितमहिमभिः पञ्चभिर्व्यूहभेदैः पञ्चाभिक्यो निरुन्धन् भवगरलभवं प्राणिनां पञ्चभावं प्राणापानादिभेदात् प्रतितनुमरुतो दैवतं पञ्चवृत्तेः पञ्चात्मा पञ्चधासौ पुरुष उपरिषद्घोषितस्तोषयेन्नः श्लिष्यद्भोगीन्द्रभोगे श्रुतिनिगरनिधौ मूर्तिभेदे स्वकीये वर्णव्यक्तिर्विचित्राः परिकलयति यो वक्त्रबाहुरुपादैः प्राणः सर्वस्य जन्तोः प्रकटितपरमब्रह्मभावस्य विद्धं क्लेशं छिन्दन् खगेशः सपदि विपदिनः सन्निधिः सन्निधत्ताम् अग्रे तिष्ठन् उदग्रो मणिमुकुरैवानन्यदृष्टेर्मुरारेः पायान्मायाभुजङ्गी विषमविषभयात् गाढमस्मान् गरुत्मान् क्षुभ्य क्षीराब्धिपाथः सह भवगरलस्पर्शशङ्की सशङ्के छायां धत्ते यदीयां हृदि हरिहृदयारोहधन्यो मणीन्द्रः आहर्तारं सुधायाः दुरधिगममहाचक्रदुर्गस्थितायाः जेतारं वज्रपाणेः सह विबुधगणैराघवे बाहुवेगात् विष्णौ सम्प्रीयमाणे वरविनिमयतो विश्वविख्यातकीर्ति देवं व्यासूत सासौ दिशतु भगवती शर्मदाक्षायणीनः वित्रासाद्वीतिहोत्रं प्रथममधिगतैरन्तिके मन्दधाम्ना भूयस्तेनैव सार्धं भवभयतरलैर्वन्दितो देववृन्दैः कल्पान्तक्षोभदक्षं कथमपि कृपया संक्षिपन् धामचण्डं
भित्वाण्डं निर्जिहानो भवभयमिहरः खण्डयत्वण्डजेन्द्रः क्षुण्णक्षोणीधराणि क्षुभिदचतुरकूपारतिम्यग्गरुन्ति त्रुट्यत्तारासराणि स्थपुटितविबुधस्थानकानि क्षिपेयुः पातालब्रह्मसौधावधिविहितमुधावर्तनान्यस्मदार्तिम् ब्रह्माण्डस्यान्तराळे बृहति खगपतेरर्भगक्रीडितानि संविच्छस्त्रं दिशन्त्या सह विजयचमूराशिषः प्रेषयन्त्या संबध्यन्त्या तनुत्रं सुचरितमसनं पक्वणं निर्दिशन्त्या येनोऽस्मद्वैनतेयो नुदतु विनतया क्लृप्तरक्षा विशेषः कद्रुसङ्केतदास्य क्षपणपणसुधा लक्षभैक्षं जिघृक्षुः विक्षेपैः पक्षतीनामनिभृतगतिभिर्वादितव्योमतोर्यः वाचालाम्बोधिवीची वलयविरचितालोकशब्दानुबन्धः दिक्कन्याकीर्यमाणक्षरदुडुनिगिरव्याजलाजाभिषेकः नाकोन्माथाय गच्छन्नरकमपि समे नागहन्ता नियन्तु ऋक्षाक्षक्षेपदक्षो मिहिरहिमकरोत्तालतालाभिगाति वेलावाः केळिलोलो विविधघनघटा कन्दुकाघातशीलः पायान्नः पादकेभ्यः पदककुलपतेर्पक्षविक्षेपजातः वातः पाताळहेला पटः पटुरवारम्भसम्रम्भधीरः किं निर्घातः किमर्कः परिपतति दिवः किं समिद्धो यमौर्वः किं स्वित्कार्तस्वराद्रिः ननु विदितमिदं व्योमवर्त्मा गरुत्मानि आसीदत्याजिहीरिषत्यभिपतति हरत्यत्तिहातातहाम्बेति आलापोद्युक्तभिल्लाकुलजठरपुटः पातु नः पत्रिनाथः आसृग्व्याप्तैरसग्भिर्दुरुपमरमदृशा शातनी शातदंष्ट्रा कोटिलोटत्करोटी विकटकटकटारावघोरावतारा भिन्द्यात् सार्धं पुलिन्द्या सपदि परिहृतः ब्रह्मका जिह्मकारेः उद्वेल्लद्भिल्लपल्ली निगरणकरणा पारणाकारणान्नः स्वच्छन्दस्वर्गिवृन्दप्रथमतममहोत्पातनिर्घातघोरः स्वान्तध्वान्तं निरुन्ध्याद्धुतधरणिपयोराशिराशीविशारेः प्रत्युद्यद्भिल्लपल्ली भटरुधिरसरिल्लोलकल्लोलमाला हाला निर्वेशहेळा हलहलबहुळो हर्षकोलाहलोरः सान्द्रक्रोधानुबन्धात् सरसि नखमुखे पादपे गण्डशैले तुण्डाग्रे कण्ठरन्ध्रे तदनु च जठरे निर्विशेषं युयुत्सु अव्यादस्मानभव्यात् अविदितनगरश्रेणिदमुष्ट्रानिवेशौ जीवग्राहं गृहीत्वा कमठकरटिनौ भक्षयन् पक्षिमल्लः अल्पः कल्पान्तलीला नटमकुटसुधासूतिखण्डो बहूनां निस्सारस्त्वद्भुजाद्रेरनुभवति मुधा मन्थनं त्वेषसिन्धुः राकाचन्द्रस्तुराहो स्वमिति कथयतः प्रेक्ष्य कद्रुकुमारान् सान्तर्हासं खगेन्द्रः सपदि हृतसुधस्त्रायताम् आयतान्नः आरादभ्युत्थितैरावतम् अमितजवोदञ्च दुच्चैश्रवस्कं जातक्षोभं विमन्थ्रन् दिशि दिशि दिविषद्वाहिनीशं क्षणेन भ्राम्यन् सव्यापसव्यं सुमहति मिषति स्वर्गिसार्थे सुधार्थम् प्रेङ्खन्नेत्रश्रियं न प्रकटयतु चिरं पक्षवान् मन्थशैलः अस्थानेषु ग्रहाणाम् अनियतविहितानन्तवक्त्रातिचाराः विश्वोपाधिव्यवस्था विगम विलुलितप्रागवागादिभेदाः द्वित्राः सूत्रामभक्तग्रहकलह विधौ अण्डजेन्द्रस्य चण्डाः पक्षोक्षेपा विपक्षक्षपणसरभसाः सर्ममे निर्मिमीरन् तत्तत्प्रत्यर्थिसारावधिविहितमृषारोषगन्धोरुषान्धैः एकः क्रीडन्ननेकैः सुरपतिसुभटैरक्षतो रक्षतान्नः
अन्योन्याबद्धलक्षापहरणविहिता मन्दमात्सर्यतुङ्गैः अङ्गैरेव स्वकीयैरहमहमिकया मानितो वैनतेयः अस्तव्योमान्तमन्तर्हितनिखिलहरिन्मण्डलं चण्डभानोः लुण्टाकेयैरकाण्डे जगदखिलमिदं शर्वरी मर्वरीति प्रेङ्कोळस्वर्गकोळस्खलदुडुनिगिरस्कन्धबन्धान् निरुन्धन् अम्भोभिस्तैर्मदम्भो हरतु तरलित ब्रह्मसत्मा गरुत्मान् यस्वाङ्गे शङ्करान्तर्गरुदनिललवत् स्तम्भिते जम्भशत्रौ कुण्ठास्त्रे सन्नकण्ठं प्रणयति पवये पक्षलेशं दिदेशा सोऽस्माकं संविधत्तां सुरपतिपृतनाद्वन्द्वयुद्धैकमल्लः माङ्गल्यं बालखिल्यद्विजवरतपसां कोऽपि मूर्तो विवर्तः रुद्रान् विद्राव्यसेन्द्रान् हुतवः सहितं गन्धवाहं गृहीत्वा कालं निष्काल्य धूत्वा निरृतिधरपति पाशिनं क्लेशयित्वा सर्पाणां छात्मिकानामृतमयपणप्रापणप्राप्तदर्पः निर्बाधं क्वापि सर्पन् अपहरतु हरेरौपवाह्यो मदम्भः भ्रुकुटीभ्रमदमितगरुक्षोभितक्ष्मान्तरिक्षः चक्राक्षो वक्रतुण्डः खरतररखरः क्रूरदंष्ट्राकराळः पायादस्मानपायाद्भयभरविगलद्दन्तशूकेन्द्रशूकः शौरेः सङ्क्रन्दनादिप्रतिभटपृतना क्रन्दनस्यन्दनेन्द्रः अर्यं नाधुर्ययोक्त्रग्रहरणभयभृता शान्तितो नूरुबन्धात् कोदण्डज्जां जिघृक्षेदिति जगितधिया शङ्कितः शङ्करेण तल्पे कल्पेतमाते मतिरिति हरिणाप्यादरेणानुनीतः पक्षेन्द्रस्त्रायतान्नः पणधरमैषी पत्रभङ्गापहारी छायाताक्ष्यानहीनां फणिमणिमुकुरश्रेणि विस्पष्टबिम्बान् त्राणापेक्षाधृतस्वप्रतिगतिमनसा वीक्ष्य जातानुकम्पः तेषां दृष्ट्वाथ चेष्टाः प्रतिगरुडगणा शङ्कया तुङ्गरोषः सर्पं दर्पोद्धतो न शमयतु दुरितं सर्पसन्तानहन्ता उच्छ्वासाकृष्टतारागणघटितमृषा मुक्तिका कल्पशिल्पः पक्षव्याधूतपाथो निधिकुहरगुहा गर्भदत्तावकाशः दृष्टिं दंष्ट्राग्रदूतीं पृथिषु पणभृतां प्रेषयन्मुत्तमाङ्गेषु अङ्गैरङ्गानि रुन्धन् अवतु पिपतिषु पत्रिणामग्रणीर्नः आवेधस्तौधशृङ्गादनुपरतगतेराभुजङ्गेन्द्रलोकात् श्रेणीबन्धं वितन्वन् क्षणपरिणमितालातपातप्रकारः पायान्नः पुण्यपापप्रचयमय पुनर्गर्भकुम्भीनिपातात् पातालस्यान्तराळे बृहति खवतेर्निर्विघातो निपातः प्रत्यग्राकीर्न तत्तत्फणमणिनिकरं शङ्कुलाकोटिवक्त्रम् तुण्डाग्रं संक्षुवाणः कुलगिरिकठिने कर्परे कूर्मभर्तुः पातालक्षेत्रपक्वद्विरसनपृतनाशालि विच्छेदशाली शैलीं नः सप्तशैली लघिमदमरसा सौतु साध्वीं सुपर्णः पर्यस्यत्पन्नगीनां युगवदसमयानर्भगान् गर्भकोशात् ब्रह्मस्तम्भप्रकम्बव्यतिषजदखिलोदन्वदुन्निद्रघोषम् चक्षुश्चक्षुश्रुतीनां सपति बधिरयत्पातु पत्रीश्वरस्य क्षिप्रक्षिप्तक्षमाभृक्षणघटितनभस्फोटमास्फोटितं नः तोयस्कन्धो न सिन्धोः समघटतमितः पक्षविक्षेपभिन्नः पातालं न प्रविष्टं पृथ्वी च विवरे रश्मिभिस्तिग्मरश्मेः तावद्ग्रस्ता हि वक्त्रक्षरितविषमषीपङ्ककस्तूरिकाङ्कः प्रत्यायातस्वयूथ्यै स्थित इति विदितः पातु पत्रीश्वरो नः बद्धस्पर्धैरिव स्वै बहुभिरपि मुखैरेककण्ठं स्तुवाने
तत्तद्विश्वोपकार प्रणीसुरगण प्रार्थितः प्राणरक्षे पायान्न प्रत्यहन्ते कमपि विषधरं प्रेषयामीति भीते सन्धित्सौ सर्पराजे सकरुणमरुणानन्तरं धाम दिव्यं क्वाप्यस्ना शर्कराढ्यं क्वचन घनतरा सृक्षटा सीधुदिग्धं निर्मोकैः क्वापि कीर्णं विषयमपरतो मण्डितं रत्नखण्डैः अध्यारूढैः स्ववारेष्वहमहमिकया वध्यवेषं दधानैः काले खेलन् भुजङ्गैः कलयतु कुशलं काद्रवेयान्तको नः वामे वैकुण्ठशय्या फणिपतिकटको वासुकि ब्रह्मसूत्रः रक्षेन्नस्तक्षकेन ग्रथितकटिकटश्चारु कार्कोटहारः पद्मं कर्णेऽपसव्ये प्रतिमवति महापद्ममन्यत्र बिभ्रते चूडायां शङ्खपालं कुलिकमपि भुजे दक्षिणे पक्षिमल्लः वर्त्याभस्वस्तिकाग्रस्फुरदरुणशिखादीप्ररत्नप्रदीपैः बध्नद्भिस्तापमन्तर्बहुलविषमषी गन्धतैलाभिपूर्णैः नित्यं नीराजनार्थैर्निजफणफलकैर्घूर्णमाणानि तूर्णम् भोगैरापूरयेयुर्भुजगकुलरिपोर्भूषणानीषणान्नः अङ्गप्रत्यङ्गलीलामृतरस विसरस्पर्शलोभादिवान्तहासानुबन्धादिव सहजमिथो वैरशङ्कोत्तमाङ्गात् रुद्रागाढोपगूढश्वसनविनिबडितस्थान योगादिवास्मति भद्राय स्नुर्भजन्तो भगवति गरुडे गाढतां गूढपादः कोटीरे रत्नकोटिप्रतिफलिततया नैकधा भिन्नमूर्तिः वल्मीकस्थान् सयूथ्यानभितैव निजैर्वेष्टनैः क्लिप्तरक्षः क्षेमं नः सौतु हेमाचलविधृतशरन्मेघलेखानुकारी रोचिश्चूडालचूडामणिरुरगरिपोरेष चूडाभुजङ्गः द्राघीयः कन्नपाशद्युतिपरिभवन विरिळयेव स्वभोगं संक्षिप्याश्नन् समीरं दरविरतमुखो निःश्वसन् मन्दमन्दम् आसीदद्गण्डभित्तिप्रतिफलनमिषात् क्वापि गूढं विविक्षुः क्षिप्रं दोषां क्षिपेन्नः खगपतिगुहनः कुण्डलः कुण्डलीन्द्रः बालाग्रग्रन्थिबद्धग्रथितपितुशिरो रत्नसन्दर्शनीयः मुक्ता शुभ्रोदराभो हरिमणिशकलश्रेणिदिश्येतरांशः विष्णग्दम्भोळिधाराव्रणकिणविषमोत्तम्भनस्तब्धवृत्तिः व्याळाहारस्य हृद्यो हरतु समदघं हारदर्वीकरेन्द्रः वैकक्ष्यक्षग्विशेषच्छुरणपरिणमच्छस्त्रबन्धानुबन्धः वक्षः पीठाधिरूढो भुजगदमयितुं ब्रह्मसूत्रायमाणः अश्रान्तस्वैरनिद्रा विरचित विविधोच्छ्वासनिश्वासवेग क्षामोच्छूनागतिर्न क्षपयतु दुरितं कोऽपि कद्रूकुमारः शिष्यद्रुद्रासुकीर्तिस्तनतट भूषृणालेपसङ्क्रान्तसारस्फारामोदाभिलाषोन्नमितपृथुभणाचक्रवाळाभिरामः प्रायः प्रेयः पटीरद्रुमविटपधिया श्लिष्टपक्षीन्द्रबाहुः व्याहन्यादस्मदीयं व्रजिनभरमसौ बृन्दसो दन्तशूकः ग्रस्तानन्तर्निविष्टान् फणिन इव शुचागाढमाश्लिष्य दुःख्यन् क्षुण्णानेकस्वबन्धून् क्षुधमिव कुपितः पीडयन् वेष्टनेन व्याळस्तार्क्ष्योदरस्थो विपुलगलगुहावाहि भूत्कारवात्या पौनः पुण्येन हन्यात् पुनरुदरगुहागेहवास्तव्यताम्नः गाढासक्तो गरुत्मत्कटितटनिकटे रक्तचण्डातकाङ्गे पक्वत्काञ्ची महिम्ना फणिमणिमसा लोहिताङ्गो भुजङ्गः सत्तासां सिद्धिकं नः सपति बहुविधं कर्मबन्धं निरुन्ध्याति विन्ध्याद्र्यालीनसन्ध्याघनघटिततटित्कान्तिचान्तुर्यधुर्यः वेगोत्तानं वितानं यजनमनुगुणं वैजयन्ती जयन्ती मित्रं नित्याभ्यमित्रं
युधि विजयरथो युग्ययोगानपेक्षः दासो निष्पर्युदासो धनुतनयभिदो निस्सहायः सहायः दोधूयेतास्मदीयं दुरितमधरितारातिपक्षस्वपक्षैः उक्षादक्षान्तकस्य स्खलति बलजितः कुञ्जरः खञ्जरीतिः क्लान्तो धातुः शकुन्तो नुगयति दया सामिरुद्धस्य दोपी ग्राहग्रस्तद्विपेन्द्रक्षतिभयचकिता कुण्ठवैकुण्ठचिन्ता नासीरोदारमूर्तिर्नर्गविगतये स्याद्विदङ्गेश्वरो नः वेगोद्वेलः सुवेलः किमिदिदमिति मिथो मन्त्रितो वानरेन्द्रैः मायामानुष्यलीलामभिनयति हरो लब्धसेवा विशेषः वैदेही कर्णपूरस्तबकसुरभिणा यः समाश्लेषितोष्णा तृष्णापारिप्लवानां स भवतु गरुडो दुःखवारिप्लवो नः दुग्धो तद्वत्प्रभूतस्वकमहिमपृथुर्विष्णुना कृष्णनाम्ना पिञ्छाकल्पानुकल्पः समघटिसुदृढो यत्प्रतिष्ठः किरीटः वीरो वैरोचनास्त्रव्रणकिण गुणितोदग्रनिर्घातवातः सङ्घातं सर्पघाती सहरतु महताम् अस्मदत्याहितानाम् रुद्ध्यात् संवर्तसन्ध्या घनपटलघनत्पक्षविक्षेपहेळ वातूलस्फालतूलाञ्चलनिचेतुलाधेयदैतेयलोकः आस्माकैः कर्मपाकैरभिगतमहितानीकमप्रत्यनीकैः दिव्यं दिव्यापदानैर्दनुजविजयिनो वैजयन्ती शकुन्तः यत्पक्षस्था त्रिवेदी त्रिगुणजलनिधिर्लङ्घ्यते यद्गुणज्ञैः वर्गस्त्रैवर्गिकाणां गतिमिह लभते नाथवद्यत्सनाथः त्रैकाल्योपस्थितात् सह त्रियुगनिधिरधादायतात्रायतान्नः त्रातानेकस्त्रिधाम्नस्त्रिजरिपुचमो मोहनो वाहनेन्द्रः सैकां पञ्चाशतं यामतनुत विरता नन्दनं नन्दयिष्यन् कृत्वा मौळौ तदाज्ञां कविकथकघटा केसरी वेङ्कटेशः तामेतां शीलयन्तः शमितविषधरव्याधि दैवाधिपीडाः काङ्क्षा पौरस्त्यलाभः कृतमितरफलैः ताक्ष्यकल्पा भवन्ति सैकां पञ्चाशतं याम् अतनुत विनता नन्दनं नन्दयिष्यन् कृत्वा मौळौ तदाज्ञां कविकथकघटा केसरी वेङ्कटेशः तामेतां शीलयन्तः शमितविषधरव्याधि दैवाधिपीडाः काङ्क्षा पौरस्त्यलाभः कृतमितरफलैः ताक्ष्यकल्पा भवन्ति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति श्री कवितार्किकसिंह सर्वतन्त्रस्वतन्त्र श्रीवेदान्ताचार्यकृतिषु गरुडपञ्चाशत् समाप्ता।